श्रीगणेशाय नमः महालक्ष्म्याष्टकं स्तोत्रं नमस्ते पीठे श्रीपीठे सुरपूजिते शङ्खचक्रगदाहस्ते महालक्ष्मी नमोऽस्तु ते नमस्ते गरुडारूढे कोलासुरभयङ्करे सर्वपाप हरे देवी महालक्ष्मी नमोस्तु ते सर्वस्ने सर्ववरदे सर्वदुष्ट सर्वदुष्टभयङ्करी सर्वदुःख हरे देवी महालक्ष्मी नमोऽस्तु ते सिद्धिबुद्धिप्रदे देवि भक्तिमुक्तिप्रदायिनी मन्त्रमुरुते सदा देवी महालक्ष्मी नमोस्तु आद्यन्तरहिते देवी आद्यशक्ति महेश्वरी योग योगसम्भूते महालक्ष्मी नमोस्तु ते स्थूलसूक्ष्ममहारोद्रे महाशक्ति महोदरे महापाप हरे देवी महालक्ष्मी नमोस्तु ते पद्मासनस्थिते देवी परब्रह्मस्वरूपिनी परमेशी जगन्मातर् महालक्ष्मी नमोस्तु ते श्वेताम्बरधरे देवी नानालङ्कारभूषिते जगत्सिते जगन्मातले महालक्ष्मी नमो सुदे महालक्ष्मी अष्टकं स्तोत्रं यः पठे भक्तिमानरः सर्वसिद्धिमवाप्नोति राज्यं प्राप्नोति सर्वदा एककाले पठे नित्यं महापापविनाशनं द्विकाले यः पठे नित्यम् धनधान्यसमन्विता त्रिकालेयपठे नित्यं महाशत्रुविनाशनं महालक्ष्मीर्भवे नित्यं प्रसन्ना वरदाश वा इतिन्द्रकृतं महालक्ष्मी आशकतोतं सम्पूर्णम्